दशकं 66 गोपीजन आह्लादनम् उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपिता जगात वाममिव गगनगतं मुनिमिवहं श्रावयितुं जगितकुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणीं एणीदृशः परं दीनाः मामा करुणासिन्धो परित्यजेति अतिचिरं विलेपुस्ताः तासां रुदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुनापुलिनेषु काममभिरन्तुं चन्द्रकरस्यन्दलसत् सुन्दरयमुनातटान्तवीथीषु गोपीजनोत्तरीयैः आपादितसंस्तरो न्यषीदस्त्वं सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वम् अङ्गनालोकमाकुली च कृशे वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभोरसविवशस्वान्तानां कान्तसुभ्रुवामददाः कन्दलितधर्मलेशं कुन्दमृदुस्मेरवक्त्रपाथोजं नन्दसुतत्वां त्रिजगत्सुन्दरम् उपगूह्य नन्दिता बालाः विरहे शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदं राधातुङ्गपयोधर साधुपरीरम्भ लोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान् श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।